गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। गोष्पदीकृतवारासम् असकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूधमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरुद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम्। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः। सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्री सीतारामाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। तस्मिन् हते राक्षस सैन्यपाले प्लवङ्गमानां वृषभेन युद्धे भीमायुधं सागरतुल्यवेगं विदुद्रुवे राक्षसराजसैन्यं। गत्वाधरक्षोऽधिपते शशंसुः सेनापतिं पावक सूनुसस्तं तच्छापि तेषां वचनं निशम्य रक्षोऽधिपः क्रोधवशं जगाम। सङ्ख्ये प्रहस्तं निहतं निशम्य शोकार्धितः क्रोधपरीतचेताः। उवाच तान् नैरुतयोधमुख्यान् इन्द्रो युधा चामरयोधमुख्यान्। नावज्ञा रिपवे कार्या यैरिन्द्रबलसूदनः सूदितः सैन्यपालो मे सानुयात्र सकुञ्जरः। सोऽहं रिपु विनाशाय विजयाय विचारयन् स्वयमेव गमिष्यामि रणशीर्षं तदद्भुतम्। अद्य तद्व्याख्यरानीतं रामं च सह लक्ष्मणं निहर्दहिष्यामि बाणौघैः वनं दीप्तैरिवाग्निभिः। अद्य सन्तर्पयिष्यामि पृथिवीं कपिशोनितैः। स एव मुक्त्वा ज्वलनप्रकाशं रथं तुरङ्गोत्तमराजयुक्तं प्रकाशमानं वपुषा ज्वलन्तं समारुरोहामर राजशत्रुः। शशङ्खभेरी पणवप्रणादैः अस्फोटितक्ष्वेलित सिंहनादैः पुण्यैस्तवैश्चाप्यभिपूज्यमानः। तदा ययौ राक्षसराजमुख्यः सशैलजीमूतनिकासरूपैः मांसादनैः पावकदीप्तनेत्रैः। बभौ वृतौ राक्षसराजमुख्यो भूतैर्वृत्तो रुद्र इवासुरेश्वरः। ततो नगर्याः सहसा महौजा निष्क्रम्य तद्वानरसैन्यमुग्रं महार्णवाभ्रस्तविदं निदर्दर्श समुद्यन्तं पादपशैलहस्तं तद्राक्षसानीकमतिप्रचण्डम् आलोक्य रामो भुजगेन्द्रबाहुः विभीषणं शस्त्रभृतां वरिष्ठम् उवाच सेनानुगतः पृथुश्रीः नानापताकाध्वजशस्त्रजुष्टं प्रासासिशूलायुधशस्त्रजुष्टं सैन्यं गजेन्द्रोपमनागजुष्टं कस्येदमक्षोभ्यमभीरुजुष्टं। ततस्तु रामस्य निशम्य वाक्यं विभीषणः शक्रसमानवीर्यः शशंस रामस्य बलप्रवेगं महात्मनां राक्षसपुङ्गवानां। योऽसौ गजस्कन्धगतो महात्मा नवोदितार्तोर्कपमा ताम्रवक्त्रः प्रकम्पयन्नागशिरोऽभ्युपैति ह्यकम्पनं त्वेनम वेहि राजन्न। योऽसौ रथस्थो मृगराजकेतुः धून्वन्धनुः शक्रधनुप्रकाशं करीव भ्रात्र्युग्र विवृष्टदंष्ट्र स इन्द्रजिन्नाम वरप्रदानः। यश्चैष विन्ध्यास्तमहेन्द्रकल्पो धन्वी रथस्थोति रथोति वीरः विस्पारयन्न चापमतुल्यमानं नाम्नातिकामोति विवृद्धकायः। योऽसौ नवार्कोदितताम्रचक्षुः आरुह्य घण्टानिनद प्रणादं गजङ्खरं गर्जति वै महात्मा महोदरो नाम स एष वीरः। योऽसौ हयं काञ्चनचित्रभाण्डम् आरुह्य सन्ध्याभ्रगिरिप्रकाशं प्रासं समुद्यम्य मरीचिनद्धं पिशाच एषो शनितुल्यवेगः। यश्चैश्चूलं निशितं प्रगृह्य विद्युत्पभं किङ्करवज्रवेगं वृषेन्द्रमास्ताय गिरिप्रकाशम् आयाति योऽसौ त्रिशिरा यशस्वी। असौ च जीमूतनिकासरूपः कुम्भपृथिव्यूढ सुजातवक्षाः समाहितः पन्नगराजकेतुः निष्पारयन् भाति धनुर्विधून्वन्। यश्चैष जाम्बूनद वज्रजुष्टं दीप्तं सधूमं परिघं प्रगृह्य आयाति रक्षो बलकेतुभूतः त्वसौ निकुम्भोद्भुतघोरकर्मा। यश्चैश्च सासापि सरोघजुष्टं पताकिनं पावकदीप्तरूपं रथं समास्ताय विभात्युदग्रो नरान्तकोऽसौ नगशृङ्गयोधी। यश्चैश्च नानाविधघोररूपैः व्याघ्रोष्टनागेन्द्रमुखाश्ववक्त्रैः भूतैर्वृतो भाति निवृत्तनेत्रैः सोऽसौ सुराणामपि दर्पहन्ता। यत्रैतदिन्दुप्रतिमं विभाति छत्रं सितं सूक्ष्मशाकमग्रम् अत्रैष रक्षोऽधिपतिर्महात्मा भूतैर्वृतो रुद्र इवा भवाति। असौ किरीटी चलकुण्डललास्यो नागेन्द्रविद्यो विन्द्योपम भीमकायः महेन्द्रवैवस्वत दर्पहन्ता रक्षोऽधिपः सूर्य इवावभाति। प्रत्युवाच ततो रामो विभीषणमरिन्दमम् अहो दीप्तो महातेजा रावणो राक्षसेश्वरः आदित्य इव दिष्प्रेक्ष्यो रश्मिभिर्भाति रावणः। सुव्यक्तं लक्षयेह्यस्य रूपं तेजः समावृतम् देवदान दानववीराणां वपुर्नैवं विधं भवेद् यादृशं राक्षसेन्द्रस्य वपुरेतत्प्रकाशते। सर्वे पर्वतसङ्कासाः सर्वे पर्वतयोधिपाः सर्वे दीप्तायुधधरा योधाश्चास्य महोजसः। भाति राक्षसराजा राजोऽसौ प्रदीप्तैर्भीमविक्रमैः भूतैः परिवृतस्तीक्ष्णैः देहवद्भिर्वान्तकः। दिष्ट्यायमद्य पापात्मा मम दृष्टिपथं गतः अद्य क्रोधं विमोक्ष्यामि सीताहरणसम्भवम्। एवमुक्त्वा ततो रामो धनुरादाय वीर्यवान् लक्ष्मणानुचरस्तस्थौ समुद्धृत्य शिरोत्तमम्। ततः स रक्षोऽधिपरात्महात्मा रक्षांसि धान्याः महाबलानि द्वारेषु चर्यागृहगोपुरेषु सुनिर्वृत्तास्तिष्ठत निर्विशङ्काः। इहागतं मां सहितं भवद्भिः वनोकसश्चिद्रमिदं विदित्वा शून्यां पुरीं दुष्प्रसहां प्रमध्य प्रदर्शयेयुः सहसा समेताः। विसर्जयित्वा सहितांस्तस्तान् गतेषु रक्षस्सु युधानियोगम्। व्यदारयद्वानर सागरौघं महाझषः पूर्णमिवार्णघौम् तमापतन्तं सहसा समीक्ष्य दीप्तेषु चापं युधि राक्षसेन्द्रं महत्समुत्पाट्य महीधराग्रं दुद्रावरक्षोऽधिपतिं हरीशः तच्छैलशृङ्गं बहुवृक्षसानं प्रगृह्य चिक्षेप निशाचराय तमापतन्तं सहसा समीक्ष्य बिभेदबाणैस्तपनीय पुङ्खैः तस्मिन् प्रबुद्धोत्तम सानुवृक्षे शृङ्गे विकीर्णे पतिते पृथिव्यां महाहिकल्पं शरमन्दकाभं समाददे राक्षसलोकनाथः सतं गृहीत्वा निल तुल्यवेगं सविस्फुलिङ्गज्वलनप्रकाशं बाणं महेन्द्राशनितुल्यवेगं चिक्षेप सुग्रीव वधाय दुरुष्टः ससायको रावणबाहुयुक्तः शक्राशनि प्रख्यवपुष्यताग्रह सुग्रीवमासाद्य बिभेदवेगात् गुहेरिता क्रौञ्चमिवोग्रशक्तिः ससायकार्तो विपरीतचेताः कूजन् पृथिव्यां निपपात वीरः तं प्रेक्ष्य भूमौ पतितं विसंज्ञं नेदुः प्रहृष्टा युधि यातुधानाः ततो गवाक्षो गवयः सुदंष्ट्रः तधर्षभो ज्योतिमुखो नभश्च शैलान् समुद्यम्य विवृद्धकायाः प्रदुद्रुवुस्तं प्रति राक्षसेन्द्रं तेषां प्रहारान् स चकारमोघान् रक्षोधिपो बाणगणैः शताग्रैः तान् वानरेन्द्रान् विबाणजालैः बिभेदजाम्बूनदचित्रपुङ्खैः ते वानरेन्द्रास्त्रितसारिबाणैः भिन्नानि पेतुर्भुवि भीमकायाः ततस्तु तद्वानरसैन्यमुग्रं प्रच्छादयामास स बाणजालैः ते वध्यमाना पतिता प्रवीरा नानद्यमाना भयशल्यविद्धा शाखामृगा रावणसायकार्ताः जग्मुः शरणं स्म रामम् ततो महात्मा स धनुर्धनुष्मान् आदाय रामः सहसा जगामा तं लक्ष्मणः प्राञ्जलिरभ्युपेत्य उवाच वाक्यं परमार्थयुक्तं काममार्य सुपर्याप्तो वधायास्य दुरात्मनः विधमिष्याम्यहं नीचम् अनुजानीहि मां प्रभो तमब्रवीन्महातेजा रामः सत्यपराक्रमः गच्छ यत्र परश्चापि भव लक्ष्मण संयुगे रावणो हि महावीर्यो रणेऽद्भुतपराक्रमः त्रैलोक्येनापि संक्रुद्धो दुष्प्रसह्यो न संशयः तस्य छिद्राणि मार्गस्य स्वच्छिद्राणि च लक्षय चक्षुषा धनुषा यत्नात् रक्षात्मानं समाहितः राघवस्य वचः श्रुत्वा परिष्वज्याभिपूज्य च अभिवाद्य ततो रामं ययो सौमित्रि राहवम् सरावणं वानर हस्तबाहुः ददर्श दीप्तोद्यत भीमचापं प्रच्छादयन्तं शरवृष्टिजालैः तान् वानरान् भिन्न विकीर्णदेहान् तमालोक्य महातेजा हनूमान् मारुतात्मजः निवार्य शरजालानि प्रदुद्रावस रावणं रथं तस्य समासाद्य भुजम् उद्यम्य दक्षिणं त्रासयन् रावणं धीमान् हनूमान् वाक्यमब्रवीत् दानवगन्धर्वैः यक्षैश्च सह राक्षसैः अवध्यत्वं त्वया प्राप्तं वानरेभ्यस्तु ते भयम् एष मे दक्षिणो बाहुः पञ्चशाकः समुद्यतः विधमिष्यति ते देहात् भूतात्मानं चिरोषितं श्रुत्वा हनुमतो वाक्यं रावणो भीमविक्रम संरक्तनयनः क्रोधात् इदम् वचनमब्रवीत् क्षिप्रं प्रहरनिःशङ्कं स्थिरां कीर्तिम् अवाप्नुहि ततस्त्वां ज्ञानविक्रान्तं नाशयिष्यामि वानर रावणस्य वचः श्रुत्वा वायुसूनुर्वचोऽब्रवीत् प्रहृतं हि मया पूर्वम् अक्षं स्मरसुतं तव एवमुक्तो महातेजा रावणो राक्षसेश्वरः आजघानानिलसुतं तलेनोरसि वीर्यवान् सतलाभ्यतस्तेन चचाल च मुहुर्मुहुः स्थित्वा मुहूर्तं तेजस्वी स्थैर्यं कृत्वा महामतिः आजघानाभिसंक्रुद्धः तलेनैवामरद्विषम् ततस्तलेनाभिहतो वानरेण महात्मना दशग्रीवः समाधूतो यथा भूमिचले चलः। संग्रामे तं तथा दृष्ट्वा रावणं तलताडितम्। ऋषयो वानराः सिद्धा नेदुर्देवा सहासुरैः। अधास्वास्य महातेजा रावणो वाक्यमब्रवीत्। साधु वानर वीर्येण श्लाघनीयोऽसि मे रिपुः। रावणेव मुक्तस्तु मारुतिर्वाक्यमब्रवीत्। दिगस्तु मम वीर्येण यस्त्वं जीवसि रावण। सकृत्तु प्रहरेदानीं दुर्बुद्धे किं विकस्तते। ततस्त्वां मामिका मुष्टिः नयिष्यति यमक्षयं। ततो मारुतिवाक्येन क्रोधस्तस्य तदाज्वलत्। संरक्तनयनो यत्नान्मुष्टिम् उद्यम्य दक्षिणम् पातयामास वेगेन वानरोरसि वीर्यवान्। हनुमान् वक्षसि व्यूढे सञ्चजालहतः पुनः। निह्वलं तु यथा दृष्ट्वा हनूमन्तं महाबलं रथेनातिरथः शीघ्रं नीलं प्रति समभ्यगात्। राक्षसानामधिपतिः दशग्रीवप्रतापवान् पन्नगप्रतिमैर्भीमैः परमर्माति भेदिभिः शरैरादीपयामास नीलं हरिचमूपतिम्। नशरोगसमायस्तो नीलः कपिचमूपतिः करेणैकेन शीलाग्रं रक्षोऽधिपतये नृजत्। हनुमानपि तेजस्वी समास्वस्तो महामनाः विप्रेक्षमाणो युद्धेप्सुः सरोषम् इदमब्रवीत्। नीलेन सह संयुक्तं रावणं राक्षसेश्वरम् अन्येन युध्यमानस्य न युक्तम् अभिधावनम्। रावणोऽपि महातेजाः तच्छृङ्गं सप्तभिः शरैः आजगान सुतीक्ष्णाग्रैः तद्विकीर्णं पपातः। तद्विकीर्णं गिरेः शृङ्गं दृष्ट्वा हरिचमूपतिः कालाग्निरिव जज्वाला क्रोधेन परवीरः। सोऽश्वकर्णान् धवान् सालान् सूतांश्चापि सुपुष्पितान् अन्यांश्च विविधान् वृक्षान् नीलश्चिक्षेप संयुगे। सतान् वृक्षान् समासाद्य प्रतिचिच्छेद रावणः। अभ्यवर्षत् सुघोरेण शरवर्षेण पावकीम् अभिवृष्टशरौघेन मेघेनेव महाजलः। ह्रस्वं कृत्वा तदा रूपं ध्वजाग्रे निपपातः। पावकात्मजमालोक्य ध्वजाग्रे समुपस्थितम् जज्वाल रावणक्रोधात् ततो नीलो ननाद च। ध्वजाग्रे धनुषश्चाग्रे किरीटाग्रे च तं हरिम्। लक्ष्मणोद हनूमांश्च दृष्ट्वा रामश्च विस्मिताः। रावणोऽपि महातेजा कपिलाघव विस्मितः। अस्त्रम् आहारयामास दीप्तमाग्नेयमद्भुतम्। ततस्ते चुक्रुशुर्हृष्टा लब्धलक्षाप्लवङ्गमाः। नीललाघवसम्भ्रातम् दृष्ट्वा रावणमाहवे। वानराणाञ्जनादेन संरब्धो रावणस्तदा सम्भ्रमाविष्टहृदयो न किञ्चित् प्रत्यपद्यत। आग्नेयेनाधसंयुक्तं गृहीत्वा रावणः शरम् ध्वजशीर्षस्थितं नीलम् उदैक्षत निशाचरः। ततो ब्रवीन्महातेजा रावणो राक्षसेश्वरः। कपेलाघवयुक्तोऽसि मायया परयानया जीवितं खलु रक्षस्व यदि शक्नोषि वानर। तानि तान्यात्मरूपाणि सृजसि त्वमनेकशः। तथापि त्वां मया युक्तः सायकोऽस्त्रप्रयोजितः। जीवितं परिरक्षन्तं जीविताभ्रंशयिष्यति। एवमुक्त्वा महाबाहु रावणो राक्षसेश्वरः सन्धाय बाणम् अस्त्रेण चमूपतिमताडयत्। सोऽस्त्रयुक्तेन बाणेन नीलो वक्षसि ताडितः। निर्दह्यमानः सहसा निपपात महीतले। पितृमाहात्म्यसंयोगात् आत्मनश्चापि तेजसा जानुभ्याम् अपतद्भूमौ न च प्राणैर्व्ययुज्यत। निसंज्ञं वानरं दृष्ट्वा दशग्रीवो रणोत्सुकः रथेनाम्बुदनादेन सौमित्रिम् अभिदुद्रुवे। आसाद्य रणमध्ये तु वारयित्वा स्थितोज्ज्वलन् धनुर्विस्फारयामास कम्पयन्निव मेदिनीम्। तमाह सौमित्रिरधीनसत्त्वो निष्पादयन्तं धनुरप्रमेयम्। अभ्येहि मामेव निशाचरेन्द्र। नवानरांस्त्वं प्रतियोर्धुमर्हः। सतस्य वाक्यं प्रतिपूर्णघोषं ज्याशब्दमुग्रं च निशम्य राजा आसाद्य सौमित्रिमवस्थितं तं कोपान्वितो वाक्यमुवाच रक्षः। दृष्ट्यासि मे राघव दृष्टिमार्गं प्राप्तोऽन्त गामी विपरीतबुद्धिः। अस्मिन् क्षणे यास्यसि मृत्युदेहं देशं संसाध्यमानो मम बाणजालैः। तमाह सौमित्रि रविस्मयानो गर्जन्त मुद्धृत्तसिताग्रदंष्ट्रं राजन् न गर्जन्ति महाप्रभाव विकस्थते पापकृतां वरिष्ठा। जानामि वीर्यं तव राक्षसेन्द्र बलं प्रतापं च पराक्रमं च। अवस्थितोऽहं शरचापबाणिः आगच्छ किं मोघ विकत्थनेन। स एव मुक्तः कुपितः ससर्ज रक्षोधिपः सप्तशरान् सुपुङ्खान्। तान् लक्ष्मणः काञ्चनचित्रपुङ्खैः चिच्छेदबाणैर्निशिताग्रधारैः। तान् प्रेक्षमाणः सहसा निकृतान् निकृत्तभोगानिव पन्नगेन्द्रान्। लङ्केश्वरक्रोधवशं जगाम ससर्ज चान्यान् निशितान् वृषत्कान्। सबाणवर्षन्तु ववर्ष तीव्रं रामानुजः कार्मुकसम्प्रयुक्तं क्षुरार्धचन्द्रोत्तमकर्णिबल्लैः। शिरांश्च चिच्छेद न चुक्षुभे च। सबाण जालान्यधतानि तानि मोघानि पश्यं स्त्रितसारिराजः। विसिष्मिये लक्ष्मणराघवेन पुनश्च बाणान् निशितान् मुमोच। स लक्ष्मणाश्चु शरान् सिताग्रान् महेन्द्रवज्रास वज्राशनितुल्यवेगान्। सन्धाय चापे ज्वलनप्रकाशान् ससज्ज रक्षोऽधिपतेर्वदाय। स च तान्न प्रचिच्छेद हि राक्षसेन्द्र छित्त्वा च तान् लक्ष्मणमां जघान। शरेण कालाग्निसमप्रभेन स्वयंभुदत्तेन ललाटदेशे। स लक्ष्मणो रावणसायकार्तः चचालचापं शिथिलं प्रगृह्य पुनश्च संज्ञां प्रतिलभ्य कृच्छान् चिच्छेद चापं त्रिदशेन्द्रशत्रोः। निकृतच्चापं त्रिभिराजघान बाणैस्तदा दाशरथिः सिताग्रेः। स सायकार्तो विचचाल राजा कृच्छ्राच्च संज्ञां पुनरासासाद। सकृत्तचापः शरताडितश्च मेघार्द्रगात्रो रुधिराव सिक्तः। जग्राह शक्तिं समुदग्रशक्तिः स्वयंभुदत्तां युधि देवशत्रुः। सतां विधूमानल सन्निकासां वित्रासिनीं वानरवाहिनीनां चिक्षेपशक्तिं तरसा ज्वलन्तीं सौमित्रये राक्षसराष्ट्रनाथः। तामपतन्तीं भरतानुजोग्रैः जगानबाणैश्च हुताग्निकल्पैः। तदापि सा तस्य विवेशशक्तिः बाह्वन्तरं दाशरथेर्विशालम्। शक्तिमान् शक्तिसमाहतः सन् मुहुः प्रज्ज्वाल रघुप्रवीरः। तं विह्वलन्तं सहसाभ्युपेत्य जग्राह राजा तपसा भुजाभ्याम्। हिमवान् मन्दरो मेरुः त्रैलोक्यं वा सहामरैः शक्यं भुजाभ्याम् उद्धर्तुं न सङ्ख्ये भरतानुजः। शक्त्या ब्राह्म्या हि सौमित्रिः ताडितस्तु स्तनान्तरे। विष्णोरचिन्त्यं स्वं भागम् आत्मानं प्रत्यनुस्मरन्। ततो दानवदर्पघ्नं सौमित्रिं देवकण्टकः तं पीडयित्वा बाहुभ्याम् अप्रभुर्लङ्घने भवत्। अथैवं वैष्णवं भागं मानुषं देहमास्थितम्। आध वायुसुतः क्रुद्धो रावणं समभिद्रवत्। आजघानोरसि क्रुद्धो वज्रकल्पेन मुष्टिना। तेन मुष्टिप्रहारेण रावणो राक्षसेश्वरः। जानुभ्याम् अपतद्भूमौ चचाल च पपात च। अस्यैः सनेत्रश्रवणैः पवाम रुधिरं बहु। विघूर्णमानो निश्चेष्टो रथोपस्थ उपाविशत्। विसंज्ञो मूर्छितश्चासीन्न च स्थानं समालभत्। विसंज्ञं रावणं दृष्ट्वा समरे भीमविक्रम ऋषयो वानराः सर्वे नेदुर्देवाः। सवासनाः। हनूमानपि तेजस्वी लक्ष्मणं रावणार्दितम् अनयद्राघवाभ्यासं बाहुभ्यां परिगृह्यतम् वायुसूनोः सुहृत्वेन भक्त्या परमया च सा शत्रूणाम् अप्रकम्प्योऽपि लघुत्वम् आगमत्कपेः तं समुत्सृज्य या शक्तिः सौमित्रिं युधि दुर्जयं रावणस्य रथे तस्मिन् स्थानं पुनरुपागता। आश्वस्तस्य निश्चलश्च लक्ष्मणः शत्रुसूदनः विष्णोर्भागम् अमीमांस्यम् आत्मानं प्रत्यनुस्मरन् रावणोऽपि महातेजाः प्राप्य संज्ञां महाहवे आददे निशितान् बाणान् जग्राह च महद्धनुः। निपातितमहावीरां द्रवन्तीं वानरीं चमूं राघवस्तु रणे दृष्ट्वा रावणं समभिद्रवम्। अथैनम् उपसङ्गम्य हनूमान् वाक्यमब्रवीत् मम पृष्ठं समारुह्य राक्षसं शास्तुमर्हसि विष्णुर्यथा गरुत्मन्तं बलवन्तं समाहितः। तच्छ्रुत्वा राघवो वाक्यं वायुपुत्रेण भाषितम् आरुरोह महाशूरो बलवन्तं महाकपिं रथस्थं रावणं सङ्ख्ये ददर्श मनुजाधिपः। तमालोक्य महातेजाः प्रदुद्राव स राघव वैरोचनमिव क्रुद्धो विष्णुरभ्युद्यदायुधः। याशब्दम् आकरोत्तीव्रं वज्रनिष्पेषनिस्वनं गिरा गम्भीरयो रामो राक्षसेन्द्रम् उवाचः तिष्ठ तिष्ठ मम त्वं हि कृत्वा विप्रयमीदृशम् क्व नु राक्षसशार्दूला गतो मोक्षम् अवाप्स्यसि। यदीन्द्र वैवस्वत भास्करान् वा स्वयंभुवैश्वानर शङ्करान् वा गमिष्यसि तं दश वा दिशोऽधवा तथापि मे नाद्य गतो विमोक्ष्यसे। यश्चैव शक्त्याभिहतस्त्वयाद्य इच्छन् विषादं सहसाभ्युपेतः स एव रक्षोगणराजमृत्युः सपुत्रधारस्य तवाद्य युद्धे। एतेन चात्यद्भुतदर्शनानि शरैर्जनस्थानकृतालयानि चतुर्दशान्यात्तवरायुधानि रक्षःसहस्राणि निषूदितानि। राघवस्य वचः श्रुत्वा राक्षसेन्द्रो महाकपिं वायुपुत्रं महावीर्यं वहन्तं राघवं रणे आजघान शरैस्तीक्ष्णैः कालानलशिखोपमैः राक्षसेनाहवेतस्य ताडितस्यापि सायकैः स्वभावतेजो युक्तस्य भूयस्तेजोऽभ्यवर्धत। ततो रामो महातेजा रावणेन कृतव्रणम् दृष्ट्वा प्लवगशार्दूलं कोपस्य वशमे इवान् तस्याभिचङ्क्रम्य रथं सचक्रं सास्वध्वजच्छत्र महापताकं ससारथिं सासनि शूलखड्गं रामप्रचिच्छेदशरैः सुपुङ्खैः। अथेन्द्रशत्रुं तरसा जघान बाणेन वज्रासनिसन्निभेन भुजान्तरे व्यूढ सुजातरूपे वज्रेण मेरुं भगवानि वेन्द्रः। यो वज्रपाताशनिसन्निपाताद् न चक्षुभेनापि चचाल राजा स रामबाणाभिहतो मृषार्तः चचाल चापञ्च मुमोच वीरः। त्वं विह्वलन्तं प्रसमीक्ष्य रामः समाददे दीप्तमदार्धचन्द्रं तेनार्कवर्णं सहसा किरीटं जिच्छेद रक्षोऽधिपतेर्महात्मा। त्वं निर्विशासी विशसन्निकासं शान्तार्चिषं सूर्यमिव प्रकाशं गतश्रितं कृत्तकिरीटकूटम् उवाच रामो युधि राक्षसेन्द्रं कृतं त्वया कर्म महत्सु भीमं हतप्रवीरश्च कृतस्त्वयाहं तस्मात् परिश्रान्त इति व्यवस्य न त्वां शरैर्मृत्युवशं नयामि। गच्छानुजानामि रणार्धितस्त्वं प्रविश्य रात्रिं च रराजलङ्काम् अश्वास्य निर्याहि रथी च धन्वी तदा बलं द्रक्ष्यसि मे रथस्थाः। स एव मुक्तो हतदर्पहर्षो निकृत्तचापश्च हताश्वसूतः सरार्धितः कृतमहाकिरीटो विवेश लङ्कां सहसा स राजा। तस्मिन् प्रविष्टे रजनीचरेन्द्रे महाबले दानवदेवशत्रौ हरीन्। विशल्यान् सह लक्ष्मणेन चकार रामः परमावाह वाग्रे तस्मिन् प्रभिन्ने त्रिदशेन्द्रशत्रौ सुरासुरा भूतगणादिशश्च ससागराः तथैव भूम्यम्बुचराश्च हृष्टाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकोनषष्टितमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी।